अस्तु मान्यः। मङ्गलाचरणं कुर्मः। ॐ विश्वानि देवसवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुव श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिर्हरिवम् तोष्टुयमानोऽप्यगुणो बिभुर्विजयतेतराम् पूर्वार्धे कथितास्तुल्य पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिगात्याय नवतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्याः। वयं स्वरप्रकरणं पठन्तः स्मः। अत्र सप्तमः पाठः अस्माकं कर्मे प्रवृत्तः। अष्टमः पाठः अधुना आरभ्यते। तत्र इतः पूर्वं यथा चितः तद्धितस्य आद्युदात्तश्च अनुदात्तौ सुप्पितौ चितः तद्धितस्य इत्यादीनि सूत्राणि पठितानि। इदानीं सूत्रमग्रिमं पठिष्यामः। कितः इति। कितः इति सूत्रम् अस्ति। अत्र अपि यथा गते पाठे चितः इत्यत्र चित् अस्य अस्ति इति चितः इति विग्रहः कृतः, तद्वदेव कित् अस्य अस्ति इति कितः। नाम प्रथमा अस्ति, षष्ठ्यर्थे एषा प्रथमा अस्ति इति। अतः अत्र पदविचारः विग्रहविचारः च सर्वः अपि चितः इत्यत्र यथा तद्वद एव। अन्तः उदात्तः तद्धितस्य इत्यादिकम् अनुवर्तते। सूत्रस्य अर्थः कितस्तद्धिता कितस्तद्धितस्य अन्तः उदात्तः इति। नाम तद्धितस्य नाम तद्धित प्रत्ययः यः कित्, कितः तद्धितस्य तस्य योगे अथवा तेन योगे सति प्रकृतिप्रत्यययोः यः समुदायः तस्य अन्तिमः उदात्तः भवति इति भावः। यद्यपि बहुच इति चित् प्रत्ययः यथा तद्वत् कित् प्रत्ययानां स्थितिः प्रायो न भवति। प्रायो न भवति नाम न भवत्येव। कित् प्रत्ययाः तत्रापि तद्धित प्रत्ययास्तु सर्वदापि प्रकृतेः परत एव भवन्ति। बहुजित्यादयस्तु प्रकृतेः प्राग् भवन्ति इति अस्माभिः चितः इति पठनवेलायां तत्र विस्तरेण विचारितमासीत्। उदाहरणमस्ति अत्र यदाग्नेयः इति। आग्नेयः इत्यत्र विचारः वयं जानीमः यत् अग्नि इति शब्दात् अग्नेर्ढक् इत्यनेन ढग् इति प्रत्ययो भवति। सः कित् आयने आयने यीनीयः फटकजगां प्रत्ययादिनम् इत्यनेन ए आदेशः आदिवृद्धि आग्नेय इति जायते। ततः कितः इति सूत्रेण अन्तोदात्तः भवति। यकारोत्तरवर्ती अकारः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन अन्ये अनुदात्ताः सम्पद्यन्ते। अतः यदाग्नेयः इति प्रत्ययः तत्र सिद्धः इति रूपं तत्र सिद्धं भवति इत्यस्य विषयः। अस्तु, दकारोत्तरवर्ती आकारः अपि अत्र अनुदात्तः गन्तव्यः शेषनिघातेन इत्यस्य अत्र विशेषः। स्पष्टः? स्पष्टं सूत्रं मान्यः? आम् आम् महोदय। अ- आम्। अस्तु, सम्यक्।
अस्माकं क्रमे अग्रिमं सूत्रमस्ति सावेका च तृतीयादिर्विभक्तिः इति। एतत् किं कथयति? आम्, तत्र सौ इति सप्तम्यन्तं पदम् अस्ति। एकाचः षष्ठ्यन्तं, तृतीयादिः प्रथमान्तं, विभक्तिः इति अपि प्रथमान्तं भवति। कर्षात् ततो ह्योन्तोदात्तः इत्यतः उदात्तः इति अनुवर्तते। अपि च तत्र अ, समस्तपदानि सन्ति सूत्रे। तृतीयादिः, तृतीया आदिः, यस्याः सा तृतीयादिः, विभक्तिः इत्यस्य विशेषणं तृतीयादिः इति। अपि च तत्र एकाचः इत्युच्यते खलु। एकः अच् यस्मिन् अथवा यस्य, सः एकाच् इति। किञ्च अत्र विशेषः अन्यः अपि अस्ति। साविति सप्तमी बहुवचनं व्याख्यानेन तन्निर्णीयते। व्याख्यानं च लक्ष्यानुरोधेन भवति। सूत्र सौ इति सुप् इत्येतस्य अवशिष्यते यः सु इति, तस्य बहुवचनान्तमिदं भवति इति भावः। अतः तत्र सूत्रार्थावलोकने तत्र यः एकाच् न सुप्रत्यये परतः यः एकाच् अस्ति, नाम तादृशी प्रकृतिः एका, यस्याम् एकः एव अच् भवति। एकाः अच् तस्यां भवति। तदा हा, ततः परा तृतीयादिर्विभक्तिः उदात्ता। हम्म, ततः परतः तृतीयादिः या कापि विभक्तिः अस्ति सा उदात्ता भवति इति भावः। सम्यक् पश्यामः। हा, हम्म, हम्म। उदाहरणं पश्यामः अत्र। इतोपि सूत्रार्थः उदाहरणैः स्फुटी भविष्यति। वाचा विरूपः इति। वाचा इत्यत्र विचारः अस्ति। वाच् शब्दात् सुप्रत्ययः। वाच् सु इति स्थिते सु एष सुप् प्रत्यय, सुप् एतस्य सु अवशिष्यते। नाम यदा वाच् शब्दात्, वाच् इति शब्दात् सुप्रत्ययः परतः विधीयते, सुपु, तदा वाच् इति एकाच् भवति। एवमपि एकाच् एव अस्ति, परन्तु किमर्थम् एतद् उच्यमानं वर्तते, तत् दलकृत्य प्रत्युदाहरणे स्फुटी भविष्यति। वाच् इति सुप्रत्यये परतः एकाच् भवति। वाच् भवति एकाच् कदा, यदा सुप्रत्ययः परतः भवति। अतः सुप्रत्यये परतः यः एकाच् भवति, तस्मात् परतः तस्मादेव शब्दात् परतः यदा तृतीयादयः अन्याः विभक्तयः भवन्ति, ताः उदात्ताः भवन्ति। अतः वाच् टा तस्य आ अवशिष्यते इति स्थिते सावेकाच् तृतीयादिर्विभक्तिः इत्यादिषु तत्र हा, अधुना एकाच् नास्ति न महोदय, वाचा इति। न, अत्र तु एकाच् नास्ति, परन्तु सुप् प्रत्यये परतः यदा एकाच् भवति, सुप् प्रत्यये परतः एषः एकाच् अस्ति, कः, वाच्। सत्यं सत्यं। किमर्थमेवम् उच्यमानमस्ति इति दलकृत्ये स्पष्टीभविष्यति। पश्य, ततः प्रकृते वाचा इत्यत्र तृतीयादिविभक्तिः का अस्ति, टा अस्ति। टा इत्यस्य आ अवशिष्यते, अस्याः उदात्तता भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन वकारोत्तरवर्गीय आकारः तत्र अनुदात्तः भवति इति।
सम्यक्। परन्तु तत्र सुप्रत्ययः नास्ति किल, सु टाप्रत्ययः नास्ति, अस्ति। सु नास्ति, अहं ता अस्ति, परन्तु सुप्रत्यये परतः सः शब्दः यस्मात् सुप् प्रत्ययः विहितः अस्ति सः एकाच् भवेत्। सप्तमी बहुवचनस्य सु इति विहितः अस्ति, सः एकाच् भवेत् तदा एव अस्तु अस्तु महोदय। इति अस्ति। इदानीं पश्यामः अस्य एवं रीत्या कथनस्य अपेक्षा का, तत् अग्रे कथयति। सौ किं नाम सुप् प्रत्यये परतः, सप्तमी बहुवचनं खलु एतत्, सुप् प्रत्यये परतः तत्र प्रकृतिः एकाज्रूपा भवति इति कुतः उच्यते इति चेत् राज्ञा इत्यादौ राज्ञा इत्यादौ एकाचोऽपि राजशब्दात् परस्यमभूत्। इदानीं स्पष्टी भविष्यति विषयः। पश्यन्तु, राज्ञ ता शब्दः कः भवति अत्र, राजन्। कः भवति, राजन्, नकारान्तशब्दः। सम्यक्। ता इत्यस्य किमवशिष्यते, आ। समीचीनम्। अलोपो नः इत्यनेन जकारोत्तरवर्तिनः अकारस्य लोपः भवति। राज न आ। स्तोश्चुनाश्चुः इत्यनेन नकारस्य ञकारः जयोर् संयोगे ज्ञः, राज्ञ राज्ञ राज्ञा इति जायते। तर्हि टा प्रत्यये परतः तु अल्लोपो नः इति कृत्वा राज न इति एकाचेव अस्ति। परन्तु सुप्रत्यये परतः राजन् इति प्रकृतिः एकाच न भवति, अनेकाच भवति। रेफोत्तरवर्ती आकारः एकः, जकारोत्तरवर्ती अकारः एकः। तत्र लोपो नः इति न प्रवर्तते अभत्वात्। लोपो नः इत्येतस्य कृते भत्वमपेक्षितम्। संज्ञा भवति। हा, अतएव उक्तं राज्ञा इत्यादौ एकाच न, राज्ञा इत्यत्र यद्यपि एकाच अस्ति लोपो नः इति कृत्वा राजशब्दात् परस्य मा भूत्। यदा नाम राजा एवं रीत्या प्रयुज्यते राजा इति, हम्म, तृतीयादिषु यथा राजभ्याम् इत्यादिषु परस्य मा भूत्, तदा न भवति। किं न भवति तत्र, उदात्तः अन्त उदात्त। तृतीयादिर्विभक्तिः उदात्ता न भवति इति तत्र उच्यते। सम्यक्। अतः एव वाच् टा नाम तत्र वाच् इति प्रकृतिः सुप् प्रत्यय परतः अपि एकाच एव भवति। राजन् इति प्रकृतिः सुप् प्रत्यय परतः एकाच न भवति इति अस्ति तत्र विशेषः। एवं खलु। अग्रे किं कथयति, राज्ञो नुते। एकक्षणम्, अग्रे किमपि अस्ति, एकाचः किं, हा अग्रे तु प्रत्युदाहरणमस्ति। राज्ञो नुते, हम्म, तर्हि राज्ञः इत्यत्र का विभक्तिः अस्ति, राज्ञः इत्यत्र तु पञ्चमी अपि भवितुमर्हति, षष्ठी अपि भवितुमर्हति। व्याख्याता अस्मिन् विषये किमपि कथयति वा। राज इति राजशब्दार्थः एकक्षणं, सः भिन्नः विचारः। अत्रत्यः विचारः एत राज्ञो नुते इति यत् प्रदत्तं, सः विचारः कुत्र अन्तर्भवति, राज्ञा। महोदय तत्र तृतीयादिर्विभक्तिः इत्युक्तं ननु अतः तत्र पञ्चम्याः षष्ठ्याः अपि भवति इति ननु तद् मया न अवगतं। भवेदेव ननु। हा भवेदेव, परन्तु तथा चेत् अन्तोदात्तता स्यात् खलु। हा, तर्हि पश्यतु एकक्षणं, तर्हि अत्र तत्र परन्तु एकाच् नास्ति ननु सुपरतः।
अतः हाँ अतः हाँ हाँ, सुपरतः एकाच नास्ति, अतः अन्तोदात्तता न भवति, आद्युदात्तता भवति इति वा? हाँ, अत्र पश्यतु, प्रत्ययः अस्ति, कः किन्तु अस्ति? महोदय तत्र अष्टाध्याय्यं तु उक्तं तत् परन्तु विभक्तिः अनुदात्तः न न अनुदात्तः दत्तम्। एतत् प्रत्युदाहरणमेव, राज्ञोऽनुदाते, एवं खलु, एतत् प्रत्युदाहरणमेव। अन् एतद् अनुदात् उक्तं खलु अत्र, सौ किं राज्ञ इत्यादौ एकाचोऽपि राजशब्दात् परस्य मा भूत्, अस्तु, सम्यक्। समीचीनम्। अतः राज्ञा इत्यत्र ज्ञा इत्येतस्य उदात्तता न भवति, तृतीया अस्ति चेदपि, सम्यक्। न तर्हि भवति। प्रकृते राज्ञो राज्ञः नुते, राज्ञः इत्यत्र पञ्चमी वा षष्ठी अपि वा यदि स्वीकृता, तर्हि सुप् प्रत्यय परतः एषा प्रकृति एकाच न भवति, अतः कारणात् अत्र अन्तोदात्तता न, न तृतीयादिर्विभक्तिः उदात्ता न भविष्यति इति खलु। हा, आगतं खलु, सम्यक्। केन अनुदात्ता तर्हि अत्र प्रत्ययः कः? ङस् अथवा ङसि, तस्य अस् अवशिष्यते। आद्युदात्तश्च, प्रत्ययः परश्च, आद्युदात्तश्च, नागतं तथापि खलु। राज्ञः इति तु आद्युदात्तः, अनुदात्तौ सुप्, हा, सुप् प्रत्ययः खलु एषः, सत्यं सत्यम्। अनुदात्तौ सुप् पितौ इत्यनेन ङस् इत्यस्य अकारः अनुदात्तः भवति, सः एव अनुदात्तः अत्र चिह्नितः अस्ति, एषः केन सूत्रेण महोदय? अनुदात्तौ सुप् पितौ इत्यनेन, एवं खलु। महोदय, आं महोदय, अवगतम्। एवं खलु वंशीजी, भवत्यापि अवगतम्? पठितं किल हा, अनुदात्तौ सुप्तौ इति हाँ, सूत्रं अनुदात्तौ सुप् पितौ आगतमस्ति। द्वितीयसूत्र आम्, प्रायः तत् सूत्रं द्वितीयसूत्रमस्ति अस्तु किल? अस्तु, अस्तु अस्तु। तेन एतद् वर्तते, अतः एतत् प्रत्युदाहरणस्य एव एषः विचारः। अस्तु, अग्रे पश्यामः किमस्ति। एकाचः किं विधत्ते राजनित्वे। हाँ, एकाचः, हाँ, इदानीम् अत्र राजन् शब्दात् ङि, तस्य इ अवशिष्यते, राजन् इ, तर्हि प्रकृते एषः, वस्तुतः एतत् प्रत्युदाहरणं सम्भवति वा? यथा, राजनि द्वे यतः वा? यतः तत्र किमुक्तं, नाम सुप् प्रत्यये परतः यः एकाच्, ततः परा तृतीयादिर्विभक्तिः उदात्ता, तर्हि राजनशब्दः तु सुप् प्रत्यये परतः एकाच् न भवति खलु। अस्तु अस्तु, सुप् प्रत्यये परतः यः एकाच्, सम्यक् सम्यक्, सुप् प्रत्यये परतः यः एकाच् इति यदि न उच्येत, तर्हि सुप् प्रत्यये परतः यः अनेकाच्, तस्यापि, तस्मात् विहिता अपि तृतीयादिर्विभक्तिः उदात्ता स्यात्, तन्न भवेत्, एतदर्थम् एकाच् इत्युक्तं, तावदेव, एवं खलु। अतः राजन् इत्यत्र किं भवति, एषः कथयति पश्यन्तु, राजशब्दः आद्युदात्तः, कथं? कनिन्युव्रिषि इत्यादि सूत्रद्वारा कनिन् प्रत्ययः, राजधातोः कनिन् प्रत्ययं कृत्वा राजन् इति शब्दः सिद्धः भवति। हम्म, कनिनन्तत्वात्, कथं कथम् अत्र स्वरः आगतः द्रष्टव्यम्। हा, अन्तोदात्तता नाम राजनी इत्यत्र इ इत्यस्य तु उदात्तता तु न भवति, यतः एकाचः इत्युक्तत्वात्, एवं खलु, अन्यथा सुप् एकाचः इति न उच्येत, तर्हि सुप् प्रत्यये परतः यः एकाच् नास्ति, अनेकाच् अस्ति, तस्मात् विहिता अपि तृतीयादिर्विभक्तिः उदात्ता स्यात् इति खलु क्लेशः, अतः एकाच् एकाचः इत्युक्तम्, एषः विषयः तु स्पष्टः खलु।
आम् महोदय। हाँ, अधुना राजनि इत्यत्र स्वरव्यवस्था द्रष्टव्या अस्ति तावदेव। राजनि इत्यत्र वयम् आदौ रेफात् परतः आकारम् उदात्तं पश्यन्तः स्मः, जकारात् परतः अकारं स्वरितं पश्यन्तः स्मः, पुनः नि इत्यत्र विद्यमानः यः इकारः तं वयम् उदात्तं पश्यन्तः स्मः। तर्हि व्याख्यात्रा उक्तं कनिन् युवजित्यनेन अत्र कनिन् प्रत्ययः अस्ति। कनिन् इत्यस्य किम् अवशिष्यते? अन् अवशिष्यते। राज अन् राजन्, तर्हि कनन् इति प्रत्ययः अस्ति। प्रत्ययः परश्च आद्युदात्तश्च, तर्हि प्रत्ययस्य आदिः यः अस्ति सः उदात्तः भवति। न कनिन् इति नित् अस्ति खलु, नित्यादिर्नित्यम् अस्तु। तेन कनिन्नन्तस्य आद्युदात्तता भवति, एवं खलु। अतः एव राजशब्दः आद्युदात्तः इत्युक्तम् इति अभिप्रायः। आद्युदात्तः चेत् तर्हि ततः कनिन् इत्यस्य यः अन् अवशिष्टः प्रत्ययः, प्रत्ययस्य आदौ विद्यमानः तु उदात्तः एव खलु स्यात्। नित् प्रत्ययान्तस्य आदिः उदात्तः। न नित्यादिर्नित्यम् इत्यस्य सूत्रार्थः एकवारं द्रष्टव्यः। पूर्वं पठितम् अस्माभिः सूत्रम्। पठितमासीत् खलु। सूत्रं किमस्ति महोदय, किम् उक्तम्? एकक्षणम् अहं पश्यामि, ततः एव अत्र स्वरव्यवस्था ज्ञाता स्यात्। सूत्रपाठः नित्यादिर्नित्यं, किं वदति? नीति नीति च, नीति नीति च नित्यं। तर्हि नीति परतः नित्यम् आदिरुदात्तता स्यात्। अस्तु, आगच्छन्तु पुनः तत्र। सम्यगेव मया उक्तं पूर्वं। तर्हि कनिन् इत्यत्र नित् परतः अस्ति, तस्मिन् परतः राज इत्येतस्य आदिः कः अस्ति? रेफोत्तरवर्ती अकारः, सः उदात्तः भवति, अतः उक्तम् आद्युदात्तः। सम्यक्। परन्तु एषः स्वरितः कुतः आगतः, तत्र अपि विचारं कुर्मः। इति चेत् जकारोत्तरवर्ती अकारः यः अस्ति सः अकारः प्रत्ययांशः एव खलु। कनिन् इत्यस्य अथवा एकक्षणम्, और नस् इत्यस्य नसि इत्यस्य भवति। अनुदात्तौ सुप्पितौ। तर्हि न, अत्र ङी प्रत्ययः अस्ति खलु। ततः अत्र किं भवेत् इति चेत् कनिन् इत्यस्य, कनिन् इत्यपि प्रत्ययः अस्ति, तस्य आदिः कः अस्ति? अ। ककारनकारयोः इति संज्ञा भवति खलु। अतः आद्युदात्तश्च इत्यनेन तस्य आद्युदात्तता स्यात्, एवं खलु। तर्हि जकारोत्तरवर्ती अकारः अपि उदात्तः। रेफात् परतः आकारः तु ञनित्यादिर्नित्यम् इत्यनेन उदात्तः उक्तः एव अस्ति। अतः एषः स्वरितः कथम् आगतः इति तदेव अवगमनं नास्ति महोदय, मम कन्फ्यूषन् एव जायमानम् अस्ति। तदेव एषः जकारोत्तरवर्ती। एकक्षणं, पाठभेदः अपि द्रष्टव्यः कदाचित्। न अन्यत्र एवमेव अस्ति भो। पाठभेदे एकः विशेषः लक्षितः। अन्यत्र पाठं पश्यन् अस्मि, नि इत्यत्र अनुदात्तता दृश्यते। अधुना आगच्छतु, वदामि, पश्यामः किञ्चित् प्रयत्नम्। अष्टाध्यायमध्ये अनुदात्तः अस्ति महोदय, नि इत्यस्य। नि इत्यत्र इकारः कः अस्ति? ङि प्रत्ययः, सः सुप्, सुप्पितौ अनुदात्तौ सुप्पितौ इत्यनेन तस्य अनुदात्तता भवति। अतः एकः अनुदात्तः तु लब्धः। सम्यक्, एषः अनुदात्तः। इदानीं र एतस्मात् परतः आ इति यः अस्ति सः तु उदात्तः भवति इति उक्तं केन? कनिनः नित्वात् नित्यादिर्नित्यम् इत्यनेन ङिति नीति च परतः, तथैव खलु तस्य सूत्रार्थः दृष्टः अस्माभिः। आम् महोदय, नित्यनित्य च परतः इत्येव। तर्हि रेफोत्रवर्ती आकारः उदात्तः। सम्यक् जातं खलु। अन्तिमः कः अस्ति? अनुदात्तः। शेषनिघातः, शेषनिघातेन जकारोत्तरवर्ती अकारः अनुदात्तः जातः। पुनः उदात्तादनुदात्तस्य स्वरितः, एतस्य स्वरितत्वम् आगतम्। समीचीनम्। भ्रमः अपगतः खलु। आम् महोदय, अवगतम्, अधुना अवगतम्। सम्यक्। एवं स्वरक्रीडा अपि बुद्धौ स्थापनीया भवति।
पुनः दलकृत्यमस्ति तृतीयादिः किम् इति। तृतीयादिषु विभक्तिषु इति किमर्थं कुतः उच्यते न ददर्श वाचम् इति। हा, सम्यक्। तर्हि सूत्रं कथमस्ति सौ एका च तृतीयादिर्विभक्तिः। अत्र कुत्र विचारः अस्ति वाचम् इत्यत्र विचारः अस्ति प्रायः। हा, वाचम् इत्यत्र विचारः अस्ति, ददर्श इत्यत्र न, वाचम् इत्यत्र। यतोहि वाच् शब्दः सुप्रत्यये परतः एकाच्, एकाच् अस्ति। परन्तु तृतीयादिषु एव तत्र तृतीयादिः या विभक्तिः सा एव तत्र उदात्ता भवति। तद्विहाय अन्या विभक्तिः उदात्ता न भवति। अतः वाचम् इत्यत्र अम् विभक्तिः या अस्ति सा उदात्तत्वं न भजते इति भावः। समीचीनम्। हाँ अतः महोदय। अतः चकारस्य तत्र स्वरितः भवति वा हा, उदात्तादनुदात्तस्य अत्र तदेव स्वरितः तदेव। अनुदात्तौ सुप्पितौ हा, अनुदात्तो तेन आद्युदात्तः। चकारोत्तरवर्ती अकारः कः अनुदात्तः। उदात्तः पर अ, आम् अतः उदात्तात् अनुदात्तस्य अनुदात्तस्य स्वरितः। स्वरितः इति स्वरितः जातः। परन्तु समीचीनम्। वकारोत्तरवर्ती आकारः उदात्तः केन। आद्युदात्तस्य इति वा? आ, आ, पाठभेदः अपि पूर्वम् दृष्टः। उक्तं न खलु। वाचं, हा, चकारोत्तरवर्ती अकारः स्वरितः अस्ति। तर्हि वाचम् इत्यत्र चकारात् परतः यः अंसः अनुदात्तौ सुप्पितौ, अनुदात्तः, सत्यम् अनुदात्तः खलु, अम् इत्यत्र अनुदात्तः। तर्हि एषः अनुदात्तः स्वरितः तदा भवेत् यदि वकारोत्तरवर्ती आकारः यः अस्ति सः उदात्तः स्यात्। ततः परमेव खलु उदात्तात् अनुदात्तस्य स्वरितः इत्येतस्य प्रवृत्तिः भविष्यति। उदात्तः एव अस्ति महोदय, तत्र काशिकायामपि तत्र वाचौ वाचः इत्यत्र उदात्तः एव अस्ति। सत्यं, परन्तु केन उदात्तता केन। एकक्षणम्, अस्माभिः प्रातिपदिकस्वरेषु एकं सूत्रं आद्युदात्तश्च अत्र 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 पश्यतु। एते प्रत्ययस्वराः खलु। कर्षात् ततो घञोऽन्तु उदात्तः उदात्तश्च वाच शब्दस्य आद्युदात्तता कथम्। क्षणमेकं, तत्रापि प्रत्यय अद्युदात्तस्य इति न भवति वा? तत् प्रत्ययस्य भवति किल, प्रत्ययस्य स्वरस्य भवति। प्रत्ययः परश्च आद्युदात्तश्च वाक् वाच। वच धातुः क्विप् प्रत्ययः भवति। वचि प्रचिति उणादिसूत्रद्वारा दीर्घः सम्प्रसारणं च भवति, वाच इति जायते। तर्हि क्विप् यदि अस्ति तर्हि कितां का व्यवस्था उक्ता अधुनैव अस्माभिः। कितां व्यवस्था उक्ता अधुनैव। इति सूत्रम् अस्ति खलु महोदय हा तत्र। हा हा, किमिति किमिति। तत्र अत्र एकं क्षणम् तत् प्रत्ययसामम् आवश्यकं तद् न भवति महोदय। वाचं वाचम् अनुदात्तः, वकारोत्तरवर्ती आकारः उदात्तः अस्ति इति तु सत्यम्, परन्तु एकक्षणं पूर्वम् इतोपि पश्यामः। वाचा अत्र तु अन्तोदात्तता पुनः अनुदात्तं पदमेकवर्जम् इत्यायातं। सम्यक्। तर्हि अत्र कथं वकारोत्तरवर्ती आकारः उदात्तः कथम्। वाच व्यवस्था का स्यात् अत्र। पूर्वं तु वाचा इति तु वकार उत्तरवर्ती अकारस्य अनुदात्तः अस्ति तत्तु खलु। शेषनिघातेन अनुदात्तं हा, पदमेकवर्जम्। अस्तु अस्तु। यतः एषः स्वरितः तदा एव खलु आगमिष्यति यदा एषः हम्म, उदात्तः स्यात् वा इत्यत्र आ।
अस्तु तृतीयादि तत्र वाचं एकक्षणं काशिकाव्याख्यानादिषु काशिकायाम् एतत् प्रत्युदाहरणमस्ति वा? पश्यामः किं आम् महोदय तत्र काष्ठिकायां किं सूत्रम् एतत् सावेकाचस् सावेका च सावेकाचस्त्रियादिर्विभक्तिः। हा अत्र पश्य तत्र तृतीयादिरिति किम् इत्यत्र वाचौ वाचः इति दत्तमस्ति परन्तु तत्र हा वा इति उदात्त एव हा अस्ति। वाचः उदात्त एव। एकक्षणं तर्हि व्याख्यानं गच्छामः। एकक्षणं राज्ञे एतेन किमेनोक्तम् इति भाति। अन्यद्व्याख्यानम् एषः पीयूषमच्छब्दविषये वदन्नस्ति तर्हि बालमनोरमा तु नास्ति अस्य प्रकरणस्य। तर्हि अस्यां व्याख्यायां च किमपि नास्ति या एषा व्याख्या अस्ति खलु। एषा व्याख्या अस्यां व्याख्यायां तु अस्मिन् विषये किमपि अन्यापि काचित् व्याख्या अस्ति खलु काचित् पश्यामः। नित्येति वाच्यं न च गोष्वान् वाच्यं किमपि नास्ति अत्र बहु लिखितं सावेका च सौपरे राज्ञेति अस्तु दोषः। तर्हि तत् चिन्तनीयम् एतत् पठितं स्यात् वा न स्मर्यते अधुना तत् कथं न ज्ञायते। वाचमित्यत्र वकारोत्तरवर्ति आकारः तत्र टीकान्तरम् अपि टीकान्तरे अपि नास्ति। अस्तु तर्हि चिन्तयामः। श्वः यावत् यदि समाधानं लप्स्यते तर्हि विचारयिष्यामि। एकक्षणं वाच् समासः अपि नास्ति अत्र। कर्षात् पुरो ङोन्दोदात्तः प्रातिपदिकस्वरेषु समाधानं द्रष्टव्यं वस्तुतः। वाच् इति प्रातिपदिकमस्ति खलु। तर्हि उञ्छादिषु तु न स्यात् कदाचित्। अन्तर्क्रियनवृषादिनां च संज्ञायाम् उपानवाचितकृतः कर्षात् ततो ङोन्दोदात्तः यत् प्रातिपदिकसम्बन्धः अस्ति अस्य। एकक्षणं फिट् सूत्रमस्ति खलु। यस् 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 किञ्चित् किञ्चित् बुद्धिः गच्छन्ती अस्ति। फिट् सूत्रस्य फिश् अर्थात् प्रातिपदिकं। फिश् अर्थात् को अर्थः प्रातिपदिकं। तत्र सन्धि क्रियते फिट् सूत्रं। हा यस् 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 तद् पठनीयं खलु अग्रे अस्माभिः। अत्र आगच्छतु वदामि। समासतिङन्त फिट् स्वराः एतत् पश्यतु। किमस्ति सूत्रं फिषोन्त उदात्तः। अग्रे पठिष्यामः। फिश् फिट् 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 फिषौ फिषः एवं रूपाणि प्रवर्तन्ते। शान्तनवाचार्यस्य व्याकरणकोशे प्रातिपदिकम् इत्येतस्य कृते फिट् शब्दः प्रयुक्तः अस्ति। षकारान्तः एषः। यथा त्विष् शब्दः भवति खलु षकारान्तः तस्य त्युट् त्युटौ त्युटः एवं रूपाणि भवन्ति। तर्हि फिषोन्तोदात्तः इति सूत्रं किं कथयति। प्रातिपदिकस्य नाम फिषः षष्ठी अस्ति। फिषः अर्थात् प्रातिपदिकस्य अन्तिमः उदात्तः भवति इति वयम् अग्रे पठिष्यामः। इदानीम् आगच्छतु अत्र। वाचम् इत्यत्र चकारात् अकारः अनुदात्तः भवति केन अनुदात्तौ सुप्पितौ इत्यनेन एवं खलु। ततः फिषोन्त उदात्तः इति फिट् सूत्रेण वाच् इति प्रातिपदिकस्य अन्त्यः यः अच् सः कः व्यपदेशीवद्भावेन आ एव आदिरपि मध्यमः अपि अन्त्यः अपि सः उदात्तः भवति। अतः उदात्तादनुदात्तस्य स्वरितः उदात्तात् परतः यः अनुदात्तः सः स्वरितः भवति इति भावः। कथञ्चित् स्मृतम् अतः लब्धं समाधानम् अन्यथा अद्य निद्रा न आगच्छति स्म।
निद्रा नाम अस्तु। समाधानम यावता न लभ्यते तावता, तो वो बोलते हैं ना हिंदी में कि वो खटकता रहता है कुछ मन में, मतलब कि यार उसका पता चल जाता कैसे कहीं से इति अतः भवतु। तर्हि इतः श्वः पठामः मन्ये। आं महोदय। हा, हा, तर्हि मङ्गलम्। ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिः हर्दिमन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते जनाः पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्जिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च तत्र स्वरप्रकरणस्य अस्माकं क्रमे अष्टमः एषः पाठः सम्पन्नतां गतः। एकक्षणम्।